गुरुभ्यो नमः हरिः वो वहस्रशीर्ष पुरुषः सहस्राक्षःसहस्रपात् स भूमिम् विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्कुलम् पुरुष हे सर्वम् यद्भूतम् यच्छ भव्यम् उदा यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायागश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोऽर्ध्व उदैत् पुरुषः भवात् पुनः ततो विश्वम् व्यक्रामत शनानशने अभि तस्माद्विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद् पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासि राज्यम् ग्रीष्म विद्मः शरद्धविः परिधयः त्रिः सप्त समिदः कृताः देवाय यद्यज्ञम् तन्वाणाः अबध्नन् पुरुषम् पशुम् तै यज्ञम् बर्हिषिः प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्ता स्वाध्यार्षयश्चये तस्मा आद्यज्ञा सर्वहुतः प्रशदाज्यं वृषदाज्यम् पशोगस्तागश्चक्रे वायव्याने आरण्याङ्ग्राम्याश्चये तस्माद्यज्ञा सर्वहुतः ऋचः सामानि जज्ञिरे चन्दा गुंसि जग्निरेतस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्ता एके चो भया दतः गावोः जग्निरेतस्मात् तस्माजाता तस्मा अजावयः यत्पुरुषं व्यदधुः कतिधाव्यकल्पयन् मुखम् किमस्य कौ बाहू कावूरोपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहो राजन्यः कृतः ऊरोतदस्य यद्वैष्यः पद्यागुम् शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायथा मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णो द्यौ समवर्तत पद्भ्याम्भो निर्दिश श्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णन्तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यसन् ते हनाकम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवा अध्यः सम्भूतः पृथिव्यैरसा आच विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे ेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीर्घाः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचम् ब्राह्मन् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहो रात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टम् मनीषाणा अमुम् मनीषाणा सर्वम् मनीषाणा ॐ तच्छञ्जोरावृणीमहे गातुञ्यज्ञाय गातुञ यज्ञपतये स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ोर्ध्वञ्जि गातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः हरिः ओम् तत्सर्वम् श्रीकृष्णार्पणमस्तु